आम् महोदय, श्रूयते। अस्तु, अस्तु। आचरणं कुर्मः। ओ विश्वामिदेव सवितर्तुरितानि परासुव यद्भद्रं तन्न आसुव वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवम् तोष्टुयमानोऽप्यगुणो विभुर्विजयते तराम् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकाध्यायनपतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं अ, तद् एकवारं स्मरामः। इयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्माकं क्रमे विंशः पाठः गतपाठः प्रवृत्तः। तस्मिन् विंशे पाठे आ, सर्वादौ तावत् वयं सूत्रं यत् पठितवन्तः तत् आसीत् शिल्पिनि शुन्। एकक्षणम् अहं स्क्रीन् दर्शयामि। एवं दृश्यते खलु पुस्तकम्? अन्यः? आमाचार्य, दृश्यते। सम्यक्। शिल्पिनि शुन्। न न, इतः पठितमासीत् वा? अथवा कश्च व्रीहिकालयोः। आमामाम्, इतः पठितमासीत्। कश्च व्रीहिकालयोः इति। हम्म। तर्हि मया किम् एकविंशः पाठः गतपाठः प्रवृत्तः खलु? आम्, एकक्षणम्। अस्य पाठस्य अहं कश्च व्रीकालो हा, कालयोः सत्यं सत्यम् इतः सूत्रम् आरभ्य गतपाठे हा, इतः पठितवन्तः। सत्यं सत्यम् इतः पठितमस्ति। एकक्षणम् अहं किं कन्फर्म् कर्तुम् इच्छामि इति चेत् कृदन्तकौमुदी। आम्, हश्चव्रीहिकालयोः इत्यतः एव पठितम्। अस्य मया एकक्षणम्, सत्यम्, अस्य मया पाठमुद्रणानि अपि स्थापितानि सन्ति। सत्यम्, एकविंशः पाठः जातः अस्ति। इदानीं द्वाविंशः पाठः, द्वाविंशात् पाठात् आरभ्य पठनीयमस्ति। एकक्षणम्। entire screen. आम्, हश्चव्रीहिकालयोः इति सूत्रमादौ पठितं। हाको हाङश्च ण्युट् स्यात् व्रीहौ काले च कर्तरि इति तस्य अर्थः अस्माभिः दृष्टः। ततः परं तत्र उदाहरणं दृष्टं। जहात्युदकमिति हायनो व्रीहिः इति। जहाति भावानिति हायनो वर्षम् इति। जिहीते प्राप्नोति इति वा इति तत्र अन्येनापि धातुना इदं भवत्येव सिद्धम् इति तत्र उक्तम्।
ततः पृसृल्वः समविहारे वन् इति सूत्रं पठितं। समविहारग्रहणेन साधुकारित्वं लक्ष्यते। नाम साधु करोति इति साधुकारी तादृशभावः अत्र लक्ष्यते इति अस्माभिः पठितं। प्रवकः सरकः लवकः इत्यादिषु उदाहरणेषु कथं साधुकारित्वं गम्यते इत्यपि अस्माभिः तत्र उदाहरणानाम् अर्थचिन्तनपूर्वकं विमर्शः कृतः। आशिषिच इति तत्र अग्रिमं सूत्रं पठितमासीत्। आशीर्विषयात् विषयार्थवृत्तेः उन् स्यात् कर्तरि इति तत्र पठितम्। जीवतात् इत्येवम् आशीर्वादार्थे जीवकः इत्यत्र उन् प्रत्ययः भवति इति दृष्टम्। ततः नन्दतात् नन्दकः आशीः अत्र प्रयोक्तुः धर्मः भवति इत्युक्ते आशासितुः पित्रादेः एषा युक्तिः भवति। जीवकः नन्दकः इत्यादिषु तत्र एवम् उन् प्रत्ययः अवगन्तव्यः। मनः एतावान् विषयः गते पाठे प्रवृत्तः अभूत्। अयं द्वा न एकविंशः पाठः अस्माकं क्रमे प्रवृत्तः आसीत्। अधुना तावत् द्वाविंशः पाठः अस्माकं क्रमे आरब्धः भवति। क्षणमेकम् अत्र गता अत्र अस्ति कर्मण्यण् तद् अपडेट् करोमि। लिस्ट् PDF संख्या अस्ति 48। एतद् गतपर्याये लेखितुं विस्मृतम्। 48 कर्मण्यण् अपि च द्वाविंशः पाठः। सम्यक् आगच्छतु। एवञ्च अस्माकं क्रमे इदानीं सत्यं द्वाविंशस्य पाठस्य आरम्भः भवति। तृतीयाध्यायस्य द्वितीयः च पादः आरब्धः भवति। समीचीनम्। तत्र प्रथमं सूत्रं पठनीयमस्ति। तद्भवति एवं कर्मण्यण् इति। अस्य पदच्छेदादिकं पश्यामः। कर्मणि सप्तमी विभक्तेः एकवचनान्तं भवति। अण् इति प्रथमान्तं भवति। प्रकृते धातोः प्रत्ययः परश्च एते अधिकाराः सम्बध्यन्ते। समीचीनम्। ततः सूत्रस्य अर्थः उक्तः। कर्मण्युपपदे इति। कथम् उपपदे इति अर्थः लब्धः भवन्तः स्मरेयुः कदाचित्। तत्र यदा अस्माभिः कृत्यप्रकरणस्य आरम्भः कृतः आसीत् तत्र पूर्वं पठिता उपपदव्यवस्था स्मारिता आसीत्। तत्रोपपदं सप्तमीस्थम् इति सूत्रेण। तत्र नाम धातोः इति अधिकारे। सम्यक्। धातोः इति अधिकारे सप्तम्यन्तानि पदानि सूत्रेषु यत्र यत्र वर्तन्ते तैः सप्तम्यन्तैः पदैः यस्य निर्देशः क्रियते निर्दिश्यमानपदार्थे यः निर्दिश्यमानपदार्थवाचकः यः शब्दः अथवा यत् प्रातिपदिकं भवति हम्म, तस्य उपपदसंज्ञा भवति। यत् पदं भवति तस्य उपपदसंज्ञा भवति। यथा कर्मणि इत्यत्र कर्मणि इति सप्तम्यन्तम् अस्ति तर्हि कर्मणि इति पदेन वाच्यत्वेन स्थितं भवति कुम्भादि। तदधुना उदाहरणम् अस्माभिः अत्र प्रस्तुतव्यम् अस्ति।
समीचीनम्। अतः वयमिदानीं तत्र अग्रे एतस्य उदाहरणं प्रक्रियां च पठिष्यामः। किमुक्तं? कर्मण्यपपदे धातोः अण् प्रत्ययः स्यात् उपपदसमासः। उपपदसमासः च उपपदमतिम् इत्यनेन सूत्रेण विधीयते इत्यपि भवन्तः जानन्ति। उपपदमतिम् इति सूत्रम् इतः पूर्वं पठितम् अस्ति, यतः समासप्रपञ्चनं कृदन्तप्रकरणात् पूर्वं वर्तते अष्टाध्याय्याम् इत्यपि वयं जानीमः। हा, अग्रे इदानीं कुम्भं करोति इति कुम्भकारः, एतस्य रूपसिद्धिः द्रष्टव्या अस्ति। कुम्भं करोति इति अत्र अ, लौकिकविग्रहः भवति। करोति इत्यत्र कृ धातुः वर्तते, करणार्थकः इति वयं जानीमः। कुम्भ कुम्भम् एतदत्र कर्म वर्तते इति स्मर्तव्यम्। कुम्भ अम् कृ इति अवस्थायां, कुम्भ अम् कृ इति अवस्थायां तत्रोपपदं सप्तमी स्थम् इत्यनेन कुम्भम् एतस्य उपपदसंज्ञा भवति। समीचीनम्। ततः प्रकृते कर्मण्यण् इत्यनेन सूत्रेण कर्मणि उपपदे अण् इति प्रत्ययः भवति। कुम्भं कृ, कुम्भ अम् कृ अण् इति जायते। अणः अ इति अवशिष्यते। समीचीनम्। अचोण्यणिति इत्यनेन ऋ वर्णस्य कृ इत्यत्र विद्यमानस्य ऋ वर्णस्य वृद्धिः भवति। उरण्डपरः इति सूत्रसाहाय्येन आर् इति रूपेण सा वृद्धिः भवति। अतः कुम्भ अम् कार अ। समीचीनम्। आम्, ततः प्रकृते इदानीम् अत्र किञ्चित् कश्चन विशेषः भवति। कः विशेषः भवति नाम, कुम्भ अत्र कर्म अस्ति। यदा तत्र अ, कृदन्तेन सह योगः भवति अथवा कृतप्रत्ययस्य योगः भवति वाक्ये, तदा कर्तरि कर्मणि च षष्ठी विभक्तिः भवति। केन? कर्तृकर्मणोः कृति इति किञ्चन सूत्रं कारकप्रकरणे पठ्यते। अतः इदानीं प्रकृते द्वितीया न तिष्ठति। कुम्भ अम् इति स्वीकृतमासीत् अस्माभिः खलु। द्वितीया न तिष्ठति। कृतप्रत्ययस्य अत्र आगमनकारणात् प्रकृते कर्तृकर्मणोः कृति इत्यनेन कर्मणि षष्ठी विभक्तिः जायते। अतः अलौकिकविग्रहे अत्र परिवर्तनं भवति। अधुना अलौकिकविग्रहः अधुना जायते अत्र कुम्भङस्कारा एवं रीत्या। कुम्भङस्कार इति स्थितौ ततः उपपदमतिङ् इत्यनेन सूत्रेण समासः भवति। उपपदं समर्थेन सुबन्तेन सह समस्यते, परन्तु सः समासः अतिङ् भवति, नाम तिङा सह न समस्यते इति तत्र तस्य अर्थः समासेषु उच्यते। ततः कुम्भङस्कार इति अवस्थायां सुबोधातु प्रातिपदिकयोः इत्यनेन सूत्रेण सुब्लुक् भवति, कुम्भकार इति जायते। ततः विभक्तिं विभक्तिकार्यं कृत्वा सुप्रत्ययः भवति, तस्य ऋत्वविसर्गादिकं कृत्वा कुम्भकारः इति प्रयोगः सिद्धः भवति। समीचीनं, स्पष्टं। कुम्भकारः एतस्य रूपसिद्धिः स्पष्टा। आम् आचार्य। सम्यक्। एकक्षणम्। आवश्यकः सन्देशः प्रेषणीयः चेत् प्रेषितः। प्रकृतमागच्छामः।
आदित्यं पश्यति इति इत्यादौ अनभिधानान् न एवमपि भवति पश्यन्तु परन्तु किं भवति किम् अत्र वक्तुम् इष्यते तदादौ अत्र पक्षं स्थापयामि यथा कुम्भं करोति इति कुम्भकारः इति साधितं खलु तद्वत् आदित्यं पश्यति इत्यर्थे आदित्यम् इति कर्मणि उपपदे दृशधातोः अणुप्रत्यये तत्र धातोः लघुपदगुणे सति ऋ एतस्य अर् इति गुणः आदित्यदर्शः इति प्रयोगः भवेत् खलु यथा कुम्भं करोति इति कुम्भकारः तद्वत् आदित्यं पश्यति इति आदित्यदर्शः तथा निर्मातुं शक्यते खलु अतः अपि च एवमेव वयं तान् तान् अ, धातून् स्वीकृत्य तत्र सन्दर्भानुसारेण कर्मपदं च योजयित्वा बहून् प्रयोगान् साधयितुं शक्नुमः खलु एवमेव कर्मपदमेव अपेक्षितं कश्चन धातुः अपेक्षितः ततः अण इति प्रत्ययं कुर्मः विषयः सम्पन्नः अस्ति अपेक्षितं अपेक्षितानि निमित्तानि यदा लब्धानि भवन्ति रूपाणि साधितानि भवन्ति अतः प्रकृते तत्र किमर्थम् आदित्यदर्शः इत्यादयः प्रयोगाः अपि प्रयोक्तुं शक्यन्ते एव खलु किमर्थं तत्र कापि समस्या अस्ति वा इति चेत् समस्या अस्ति का समस्या अस्ति पश्यन्तु किं वदति आदित्यं पश्यति इत्यादौ तु नाम एतादृशेषु प्रयोगेषु तु तत्र अनभिधानात् न एतादृशप्रयोगाणां तत्र अभिधानमेव नास्ति वाङ्मयि एतादृशः व्यवहारः अथवा एतादृशाः प्रयोगाः न दृश्यन्ते अतः एताद् नाम क्वचित् सूत्राणि सन्ति चेदपि तैः बहुविधानि उदाहरणानि साधयितुं शक्यन्ते चेदपि तत्र अनभिधानात् सूत्रस्य प्रवृत्तिं न कुर्मः अत्र एषः कथयति पश्यन्तु व्याख्यातः एतच्च भाष्ये स्पष्टम् नाम इदं भाष्ये उक्तम् अस्ति अतः भाष्यकारस्य तत्र सिद्धान्तं पुरस्कृत्य एव वयमत्र एवं प्रतिपादयामः यत् आदित्यं पश्यति इत्यादिषु आदित्यमिति उपपदे सति दृशधातोः पश्यति इत्यत्र मूलतः दृश् इत्येव खलु धातुः तस्मात् अणप्रत्ययः न भवति अतः तत्र वाक्यमेव प्रयोक्तव्यम् आदित्यं पश्यति इति वाक्यमेव प्रयोक्तव्यं वयं तत्र अणप्रत्ययं कृत्वा अपि च समस्तपदं कर्तुं न शक्नुमः समास आचार्य क्षम्यताम् आम् अत्र अनभिधानात् इत्युक्ते व्यवहारे शिष्टप्रयोगे एषः प्रयोगं नास्ति इति कृत्वा कर्तुं न शक्यते खलु सत्यम् इदमेव महोदय अस्तु अस्तु इदमेव यतः व्याकरणशास्त्रं नाम किम् इदं तु प्रयुक्तानाम् अन्वाख्यानम् अस्ति अर्थात् ये प्रयोगाः वाङ्मये कृताः वर्तन्ते लोके वेदे च तेषामेव वयम् अन्वाख्यानं कुर्मः पाणिनिवर्येण तु यावच्छक्यं बहु कृतं योगबलेनापि योगसामर्थ्यमपि तस्य यावत् आसीत् तावत् सः बहु यत्तवान् परन्तु तस्य कार्यम् अद्वितीयं तत्र तु कस्यापि संशयः नास्ति परन्तु
कियद् वा कुर्यात्। अतएव भाष्यकारः पतञ्जलिः कथयति, बृहस्पतिः दिव्यं वर्षसहस्रम् इन्द्राय प्रोवाच नान्तं जगाम। एवं खलु, नाम दिव्यवर्षसहस्राणि सहस्रं यावदपि शब्दस्य उपदेशं कृतवान् इन्द्राय बृहस्पतिः, तथापि समाप्तिं न गतवान्। अतः अस्ति तथा इदानीं यथा वाङ्मये प्रयोगः अस्ति तस्य वयं व्याख्यानम् अन्वाख्यानं कुर्मः। यदि प्रयोगः नास्ति तर्हि तस्य क्वचित् एवमपि वक्तुम् आपतति यत् अभिधानं नास्ति अतः अभिधानात् न प्रवर्तते इति। यद्यपि निषेधाः प्रतिषेधाः स्वयं पाणिनिना अपि उक्ताः, उत्तरवर्तिभ्यां ऋषिभ्यामपि उक्तम्, तथापि बहुषु विषयेषु एतादृशाः सिद्धान्तः अपि आश्रयणीयः भवति। यत्र किमपि निषेधार्थं वार्तिकं न दृश्यते, यथा एतदेव अस्ति खलु, आदित्यम् इति उपपदे सति दृशधातोः अणप्रत्ययः न भवतु, एतदर्थं निषेधवचनं न तु सूत्रकारस्य दृश्यते न च वार्तिककारस्य दृश्यते। अतः अत्र इतोपि अनुसन्धानं कृतवान् पतञ्जलिमहोदयः। महोदयेन उक्तं, भोः अत्र एतादृशाः प्रयोगाः यद्यपि व्युत्पादयितुं तु कथञ्चित् शक्याः, परन्तु तेषाम् अभिधानं नास्ति, अनभिधानात् तेषां प्रयोगः न करणीयः इति भावः। समीचीनम्, अस्तु। आम् आचार्य, धन्यवादः। तर्हि इदानीं वयम् अग्रे गच्छामः। अग्रे वार्तिकम् एकम् अस्ति। शीलिकामि भक्ष्याचरिभ्यो नः इति। अत्र अस्य वार्तिकस्य कः अर्थः? शीलिश्च कामिश्च भक्षिश्च। शीलिकामि भक्षयः, तेभ्यः न चरिश्च, चरि अपि अस्ति। शीलिकामि भक्ष्याचरिभ्यः, चरि नास्ति, आङ् उपसर्गः, आचरि आङ् उपसर्गः अपि। आचार्य आम्, आचरिश्च भक्षिश्च आचरिश्च आङ् उपसर्गः अपि अस्ति। अतः एवमत्र विग्रहः अवगन्तव्यः। तेभ्यः शीलिकामि भक्ष्याचरिभ्यः इति। कामि अत्र धातुः णिजन्तः गृहीतः वर्तते। णियन्तः णियन्तः कमे णिङ् इति उच्यते खलु। अस्तु, तद् उदाहरणसमये चर्चिष्यते। आ, प्रत्ययः अत्रैव गृहीतः वर्तते, आणः इति। तर्हि वार्तिकस्य अर्थः कः भवति? तत्र शीलि एषः अपि वस्तुतः चुरादिस्थः धातुः, शीलसमाधौ इति। कामि एषः तु बहुवादिकः एव, परन्तु णिङन्तः कमेरणिङ् इत्यनेन णिङन्तः गृहीतः वर्तते। कमुकान्तौ इति मूलतः धातुः भवति। भक्षि अत्र भक्ष अदने इति धातुः भवति। आङ् उपसर्गपूर्वकः चर गतिभक्षणयोः इति धातुः आचरि इत्यत्र च भवति। सम्यक्, क्वचित् शीली इति णिजन्तः अस्ति, कामि इति णिङन्तः अस्ति, भक्षि इति भक्षि आचरि इत्यनयोः तु प्रकृते इकानिर्देशः कृतः अस्ति इति चिन्तनीयम्। अथवा आम्, भक्षतः प्रायः एतत्रापि अस्ति वा इति चुरादिगणे, तथा चेत् स्वार्थनिजन्तः ग्राह्यः। अस्तु, आम्, किं कथयति? अणोपवादार्थं वार्तिकं नाम एतेषु, नाम कर्मण्युपपदे एतेभ्यः धातुभ्यः तत्र अण इति प्रत्ययः न भवेत्, परन्तु अण प्रत्ययः एव भवेत्।
अण् प्रत्ययस्य बाधः जातः भवतु तदर्थमिदं वार्तिकं कृतमस्ति। एकं रूपं साधयामः आदौ, ततः पुनः अत्र किञ्चित् सिद्धान्तचर्चां कृत्वा अग्रे गच्छामः। अन्यानि उदाहरणानि अपि साधयिष्यामि। मांसशीला इति। मांसं शीलयति। मांसम् इति कर्मण्युपपदे शीलि धातु नाम शील इति भवति किम्? शील समाधौ इति भवति, तस्मात् णिच् प्रत्ययः तत्र क्रियते। स्वार्थे णिच् सत्यापपाशरूपवीणादोलश्लोकसेनालोमत्वचवर्मवर्ण चूर्णचुरादिभ्यो णिच् इति अस्ति खलु सूत्रम्। तेन मांस तर्हि शील णिच्, णिचः इ अवशिष्यते। शील इ शीलि इति जायते। ततः अणप्रत्ययः भवति एतेन वार्तिकेन। अण एतस्य अ अवशिष्यते। मांसशीलि अ णेरणिटि णेरणिटि इत्यनेन सूत्रेण प्रकारोत्तरवर्तिनः इकारस्य लोपः भवति, अर्थात् णिचः लोपः भवति। मांसशील अ मांसशील, ततः अजाद्यतष्टाप् इत्यनेन स्त्रीत्वविवक्षायां टाप् प्रत्ययो भवति। मांसशीला रमा शब्दवत् रूपाणि भवन्ति। मांसशीला मांसशीले मांसशीलाः इति। तत्र किमर्थमेवम् एष प्रयोगः किम् अणप्रत्ययेन साधयितुं न शक्यते स्म वा कर्मण्यण् इत्यनेन इति चेत् न साधयितुं शक्यते। पुल्लिङ्गे तु साधयितुं शक्यते मांसशीलः इति। पुल्लिङ्गे तु अणप्रत्ययेनापि सेत्स्यति, परन्तु स्त्रीलिङ्गार्थं विशिष्य अणग्रहणं कृतम्। तत्र अण टिड्ढादिषु पठितः। कुत्र? टिड्ढाणै द्वै सजदत्नै मात्र च तय ठक्ठं किङ्करपः इति स्त्रीप्रत्ययविधाने। टिड्ढाण अण अण, तर्हि अणप्रत्ययः यदि यत्र स्यात् तर्हि अण्णन्तलक्षण ङीप् स्यात्। तथा चेत् मांसशीली इति अनिष्टः प्रयोगः स्यात्। समीचीनम्। अतः एवं रीत्या अत्र अणप्रत्ययस्य विधाने प्रयोजनम् अवगन्तव्यम्। शीलसमाधौ इति अर्थः दत्तः अस्ति, अन्यः अर्थः अस्य धातोः स्यात् वा? नाम मांसशीला इत्यनेन किम् अवगन्तव्यं, कः अर्थः अवगन्तव्यः इति चलति मम मनसि। एकक्षणं पश्यामः। तु पाठे शीलधातुं पश्यन् तस्य अन्येपि अर्थाः स्युरेव वा इति। शीलसमाधौ एषः तु भ्वादिगणे अस्ति। शील उपधारणे ओह हाँ सम्यक्। टु वेयर टु रिकॉग्नाइज। समाध्यर्थकः तु भ्वादिगणे अस्ति। आम् ततः णिजन्तः करणीयः चेत् हेतुमण्णिच् अपि भवितुम् अर्हति यदि समाध्यर्थकः ग्राह्यः। चुराद्यर्थकः ग्राह्यः तथा तदा तदा एव स्वार्थे णिच् प्रत्ययः भविष्यति सत्यापपाश इत्यादीन्। तथा चेत् मांसशीला इति उदाहरणं तु भविष्यति, परन्तु एतादृशे हम्म, एतादृशे अर्थे कदाचित् तत्र अर्थसङ्गतिः भवितुमर्हति इति अहं चिन्तयामि। समाध्यर्थे तु
हा समाध्यर्थेऽपि अर्थसङ्गतिः भवितुम् अर्हति काचित् तादृशी या मांसस्य मांसविषये एव तत्र न चिन्तनं करोति मननं करोति मांसस्य एव मांसे एव यस्याः एकाग्रता वर्तते मांसस्य एव पूजां करोति अथवा एतादृशी काचित् या मांसनिर्मितं किमपि धरति टु वेर् इति अस्ति खलु अथवा मांसम् एव मया भोक्तव्यम् इति एतादृशीम् उपधारणां करोति अतः एतादृशाः अर्थाः स्वीकर्तुं शक्यन्ते इति अहं चिन्तयामि विशिष्य वाङ्मये प्रयोगाः कस्मिन् सन्दर्भे प्रयुक्ताः इति तु द्रष्टव्यं सः विषयः अनुसन्धानस्य भवितुम् अर्हति मन्यः अस्तु अग्रे पश्यामः मांसकामा इति अस्ति तर्हि प्रकृते मांसं कामयते तावदेव मांसमिति उपपदे सति कमु धातुः अस्ति खलु तादृश तस्मात् धातोः कमु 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 धातु कमु कान्तौ इति यद्यपि भवति कान्तिः नाम तत्र इच्छा इति भवति तर्हि कम् मांस कम् अणिङ् अणिङ्गादौ भवति कमेरणिङ् इत्यनेन स्वार्थे भवति सः नाम धातोः अर्थे एव भवति आ, ततः अत उपधायाः इत्यनेन उपधः वृद्धिः भवति अणिङः इ अवशिष्यते मांस कामि अणप्रत्ययः अण एतस्य अ अवशिष्यते मांस कामि अ अणेरणैटि इत्यनेन पूर्वत् णिङः लोपः मांसकाम अत्रापि अजाद्यतष्टाप् इत्यनेन अदन्तलक्षणष्टाप् भवति मांसकामा इति उदाहरणं सिद्धं भवति अत्र तु अर्थः स्पष्टः एव मांसम् इच्छति या सा मांसकामा काचित् व्याघ्री सिंही अथवा मनुष्येषु अपि काचित् महिला भवितुम् अर्हति अस्तु मांसभक्षा भक्षधातुः चुरादिगणे अपि अस्ति अतः मांसं भक्षयते इति विग्रहे अत्र तु सरलम् अस्ति सर्वं पूर्वदेव प्रक्रिया अस्ति मांसभक्ष अणिच् सत्यापपाश इत्यादीनि अणिच् अणप्रत्ययः अणेरणीटि मांसभक्ष मांसभक्ष अदन्तलक्षणटापि मांसभक्षा इति रूपं सिद्धं भवति तदेव सर्वत्र अत्र अणः बाधनाय एव अणविधानं येन ङीप् न प्रवर्तेत तावदेव अग्रे पश्यन्तु कल्याणम् आचरते अथवा कल्याणम् आचरति आचरते इति तु न भवेत् आचरति इति भवेत् क्षणं व्याख्याता विग्रहविषये किमपि कथयति वा हा नैव परस्मैपदत्वमेव अस्ति अत्र पश्यतु कल्याणम् आचरति इति विग्रहः सर्वत्र टाप् कल्याणस्य आचरणं करोति कल्याणं नाम मङ्गलं मङ्गलभूतं कार्यं दक्षिणे तावत् आन्ध्रे तेलङ्गाना इत्यादिषु कल्याणशब्दः विवाहार्थेऽपि अस्ति संस्कृते तु तथा नास्ति संस्कृते लक्षणया कल्याणशब्दः विवाहार्थे प्रयोक्तुं शक्यः गृहस्थाश्रमप्रवेशः कल्याणाय एव उत्तमरीत्या जीवनमग्रे चलतु एतादृशकल्याणार्थम् अस्तु अतः लक्षणया सः संस्कारोऽपि कल्याणः इति परन्तु तथा संस्कृते यद्यपि प्रयोगाः न सन्ति कल्याणः नाम मङ्गलम् अथवा कस्यचित् क्षेमः तर्हि कल्याणम् आचरति कल्याण उपपदे सति आङ् उपसर्गपूर्वकात् चरधातोः अणप्रत्ययः भवति
अत उपधायाः इत्यनेन उपधावृद्धिः भवति। सम्यक्। कल्याण आचार सवर्णदीर्घ कल्याणाचार ततः अदन्तलक्षणे टापि कल्याणाचारः इति अत्र उदाहरणं भवति। नाम कल्याणं कल्याणपथे एव आचरणं करोति सर्वदापि एतादृशी काचित् कल्याणाचारा इति भवति। अग्रे पुनः एकम् एतेषु उदाहरणेषु विषयः स्पष्टः खलु मान्यः? हरिः ओम्। आम् लक्ष्मण आचार्य। हरुषा आम्। महोदय। अस्तु, व्यस्ता स्यात्। अग्रे पश्यामः। अग्रे वार्तिकम् अस्ति इतोपि। ईक्षि क्षमिभ्यां च इत्यस्ति, पश्यन्तु। कोऽर्थः? नाम ईक्ष इति धातुः यः वर्तते दर्शनार्थकः, सम्यक्। अपि च क्षमूष क्षन्तव्य क्षमु सहने सहनार्थकः क्षमु धातु, सः च यः धातुः वर्तते इति आभ्यां द्वाभ्यां धातुभ्याम् अपि कर्मणि उपपदे सति अण् इति प्रत्ययः वक्तव्यः इति अस्य सूत्रस्य अर्थः। क्षन्तव्य वार्तिकस्य अर्थः उदाह्रियते। सुखप्रतीक्षा इत्यस्ति। तर्हि प्रकृते कथं विग्रहः कर्तव्यः? सुखं प्रतीक्षते, सुखस्य प्रतीक्षां करोति या सा सुखप्रतीक्षा। यदि यः अस्ति कश्चन तर्हि तत्र तु सुखप्रतीक्षः इति भविष्यति। उपपद समासार्थः यदि ग्राह्यः तदा तु सुखस्य प्रतीक्षां न सुखं प्रतीक्षते या सा सुखप्रतीक्षा भवति। षष्ठीसमासे तु भिन्नार्थः भवति। सुखस्य प्रतीक्षा सुखप्रतीक्षा। तर्हि कर्तृर्थः तत्र न भविष्यति। प्रकृते तु कर्तृर्थे अस्ति अणप्रत्ययः। नाम सुखं प्रतीक्षते या सा सुखप्रतीक्षा। तर्हि किमपि नास्ति। सुखम् इति उपपदे सति प्रति उपसर्गपूर्वकात् ईक्षधातोः क्षमिभ्याञ्च अनेन सूत्रेण अणप्रत्ययः भवति। तर्हि सुखप्रतीक्ष सुखप्रतीक्षा ततः टापि अजाद्यतष्टापितेन टापि सुखप्रतीक्षा इति रूपं सिद्धं भवति। उदाहरणम् अन्यदपि पश्यामः। बहुक्षमते इत्यर्थे प्रयोगः साधनीयः बहुक्षमा इति। अत्र बहु इति उपपदे सति द्वितीयान्ते उपपदे सति बहुं क्षमते। द्वितीयान्ते उपपदे सति बहु क्षम क्षम धातोः क्षमुसहने इत्युक्तम्। उदित धातुः अस्ति तस्य क्षम इत्येव अवशिष्यते। बहु क्षम ण ण एतस्य अ अवशिष्यते। बहु क्षम अ बहु क्षमा। ततः टापि सति बहु क्षमा आ सवर्णदीर्घे च सति बहु क्षमा विभक्तिकार्ये कृते बहु क्षमा इति रूपं सिद्धं भवति मान्यम्। समीचीनम् इति एतत् उदाहरणद्वयम् अत्र उक्तं भवति।
एषः विषयः स्पष्टः यदि तर्हि अग्रे अत्र विशेषं कञ्चन कथयति। प्रश्नं करोति आदौ। कथं तर्हि गंगाधर भूधरादयः, गंगाधर भूधरादय नाम अत्र प्रश्नस्य विवक्षा का अस्ति? प्रश्नस्य विवक्षा एषा अस्ति यत् गङ्गां धरति इति गङ्गाधारः इति भवेत् खलु। यथा कुम्भकारः इत्यत्र यथा कृ धातुः ऋकारान्तः, तद्वदेव गङ्गां धरति इति विग्रहे धरति इत्यत्र धृ धातुः ऋकारान्तः। अतः अणप्रत्यये सति अ, अचुण्यणिति इत्यनेन ऋ एतस्य स्थाने वृद्धौ च सत्याम् गङ्गाधारा इति खलु प्रयोगः स्यात्। अतः गङ्गाधारः इति प्रयोक्तव्यम्। एवमेव भुवं धरति इति भूधारः इति खलु प्रयोगः स्यात्। परन्तु तथा तु न भवति खलु। गङ्गाधारः इति अनिष्टः प्रयोगः, भूधारः इत्यपि अनिष्टः प्रयोगः। यः तु व्यवहारः वाङ्मये श्रूयते सः तु अयमेव अस्ति यत् गङ्गाधरः इति, भूधरः इति इत्येव खलु व्यवहारः श्रूयते। तर्हि कथम् एते प्रयोगाः वक्तव्याः इति चेत् तत्र उपायं सूचयति, कञ्चन उपायं सूचयति। कथयति कर्मणः शेषत्वविवक्षायां भविष्यन्ति। एतस्य कः अभिप्रायः तदहं बोधये। पश्यन्तु, कर्म गंगाधर इत्यत्र कर्मपदं किमस्ति? गंगाम्। अथवा कर्म किमस्ति इति पृच्छामः चेत् गंगा इति। भूधर इत्यत्र च कर्मपदं किम् अस्ति इति चेत् भू इति। तर्हि कर्मणः शेषत्वविवक्षा क्रियते। शेषत्वविवक्षा नाम का? शेषः नाम अत्र कः इति चेत् कारक कारक प्रातिपदिकार्थ व्यतिरिक्तः स्वस्वामि भावादि संबंधः शेषः भवति इत्युच्यते कारकप्रकरणे। यथा षष्ठी शेषे इति उदाहरणं इति सूत्रं वयं यदा तत्र पठामः, सः कः भवति? सः सम्बन्धः इत्येव भवति। अतः प्रकृते कर्मणः शेषत्वविवक्षा नाम कर्मणः सम्बन्धत्वविवक्षा इति अर्थः अत्र सरलतया अवगन्तव्यः। तत्र कारके एकः सिद्धान्तः उच्यते, कर्मादीनामपि शेषत्वविवक्षायां षष्ठ्येव इति। नाम कर्मादीनि यानि पदानि भवन्ति तेषाम् अपि शेषत्वविवक्षायां षष्ठीविभक्तिः एव भवति इति भावः। यथा मातरं स्मरति, कर्मपदं मातरम् इति अस्ति, अथवा माता कर्मरूपा अस्ति। तस्यां यदि सम्बन्धविवक्षा अस्ति तर्हि षष्ठीः भवितुमर्हति। मातुः स्मरति कर्मादीनां कारकाणाम्। एवमेव प्रकृते अपि तत्र गंगा भू इत्यादीनि यानि कर्मपदानि सन्ति तेषु शेषत्वविवक्षा क्रियते, नाम सम्बन्धविवक्षा क्रियते। तदा धरः इति प्रयोगः च पृथक्तया साध्यते। धरति इति धरः पचादिगणे धृधातोः अन्तर्भावं विधाय
तत्र कर्तृर्थे अच् प्रत्ययः क्रियते धरति इति धरः नाम धारणं करोति यः सः धरः ततः अत्र षष्ठ्यन्ततया विग्रहः क्रियते गङ्गायाः धरः गङ्गाधरः भवति भुवः धरः भूधरः भवति एवं रीत्या अत्र वयं प्रकारान्तरेण विभक्त्यन्तरम् आदाय समासनिर्वाहं कर्तुं शक्नुमः प्रयोगस्य सिद्धिः भवितुम् अर्हति परन्तु कर्मण्यण इति इत्यनेन तु अत्र व्यवस्था वक्तुं न शक्यते अथवा उपपदमतिम् इत्यनेन अत्र व्यवस्था वक्तुं न शक्यते यतोहि तथा चेत् तर्हि अत्र गङ्गाधारः भूधारः इत्यादयः प्रयोगाः स्युः इति भावः समीचीनं मान्यः अवगम्यते किं वदन्ति आचार्य तत्र पुनः एकवारं कथं कथं गङ्गाधरः इति भवति पुनः वदामि वा अस्तु नाम अन्त्ये अन्त्ये वदामि किञ्चन अवगतम्। वदामि पश्यतु शङ्क्यते आदौ शङ्का क्रियते यथा कुम्भं करोति इति कुम्भकारः तद्वत् गङ्गां धरति अथवा भुवं धरति इति भूधारः इति भवेत् खलु यथा यथा तत्र कृधातुः अस्ति तद्वत् कृधातोः ऋवर्णः अस्ति तद्वत् प्रकृतेपि धृ इति धातौ ऋवर्णः अस्ति तस्य च अचुन्यणिति इत्यनेन वृद्धिः स्यात् खलु अतः गङ्गाधारा आम्। भूधार इति स्यात् परन्तु तथा तु वाङ्मये प्रयोगः न श्रूयते वाङ्मये तु गङ्गाधरः भूधरः इति श्रूयते तर्हि तत्र उच्यते सत्यं प्रयोगाः श्रूयन्ते परन्तु अपेक्षितं नास्ति यत् तत् उपपदसमासत्वेनैव साधनीयं तत्तु प्रकारान्तरेणापि सेत्स्यति षष्ठीसमासः तत्र ग्राह्यः षष्ठीसमासः तदा एव भविष्यति यदा अत्र विग्रहे षष्ठीश्रवणं भविष्यति तर्हि विग्रहः कथं करणीयः गङ्गायाः धरः धरति इति धरः गङ्गायाः धरः गङ्गाधरः भुवः धरः भूधरः तत्र च गङ्गा या अस्ति कर्मरूपा भूः च या अस्ति कर्मरूपा तया गङ्गया तया च भुवा नाम शेषत्व विवक्षा क्रियते नाम सम्बन्ध विवक्षा क्रियते कारकप्रकरणे भवती श्रुतवती स्यात् कर्मादीनामपि आम्। सम्बन्धविवक्षायां षष्ठ्येव इति यथा मातुः मातरं सम्बन्धमात्रविवक्षणे स्मरति इत्यस्य स्थाने मातुः स्मरति इत्यपि वक्तुं शक्नुमः इति स्मरति। अतः तथा गङ्गायाः आम्। धरः भुवः धरः इत्येवं विग्रहं कृत्वा षष्ठी इति समासः उच्यतां प्रयोगसिद्धिः भविष्यति स्पष्टम् सम्यक् आम्। उत्तमम् तर्हि लक्ष्मणन् महोदय स्पष्टम् अग्रे गच्छामः भवतः अपि आम् स्पष्टम् आचार्य अस्तु आम् अग्रे सूत्रमस्ति वामश्च इति प्रकृते द्वे पदे स्तः वामः पञ्चमी विभक्तेः एकवचनान्तं भवति अ, च इति अव्ययपदं भवति विग्रहं पश्यामः विग्रहः कथं भवति वाश्च वाश्च माश्च सम्यक् एतेषां समाहारद्वन्द्वः अस्ति यथा भवन्तः विश्वपा इति आकारान्तम् एकं शब्दं पठितवन्तः स्युः जानीयुः तस्य विश्वपा इति शब्दस्य पञ्चमी विभक्तेः एकवचनं किं भवति विश्वपः तद्वत् प्रकृतेपि वा मा एतस्य समाहारद्वन्द्वे विद्यमानस्य पञ्चमी विभक्तेः एकवचनं वा मः इति भवति नाम एतस्मात् परे इति अत्र एकः विषयः अस्ति
यद्यपि सः विषयः बहुवारं पूर्वमपि चर्चितः अस्ति। समाहारद्वन्द्वः यदि उच्यते तर्हि तु वा वा मा इति एतस्य आकारान्तता न भविष्यति। किमर्थम्? यतः समाहारद्वन्द्वे द्वन्द्वस्य नपुंसकता भवति। स नपुंसकम् इति उक्तम् अस्ति स्वयं सूत्रकारेण। नपुंसकता यदि स्यात् तर्हि ह्रस्वो नपुंसके प्रातिपदिकस्य इत्यनेन ह्रस्वः स्यात्। यथा श्रियं पाति यत् कुलं तत् कुलं श्रीपं कुलम् इत्यादिषु वदामः। तथा चेत् ह्रस्वः यदि स्यात् तर्हि ह्वा वा म इति अकारान्तस्य शब्दस्य तु पञ्चम्यन्तं रामात् इतिवत् ह्वा वा मात् इति खलु स्यात्। ह्वा वा माच्च इति खलु सूत्रं वक्तव्यम्। समाहारद्वन्द्वः अपि उच्यते पुनः विश्वपः इति पुल्लिङ्गवत् ह्वा वा मः इति आकारान्तपुल्लिङ्गवत् रूपमपि उच्यते। कथम् अयं सम्भवः इति चेत् तत्र उच्यते समाहारेऽपि अत्र पुंस्त्वम् आर्षम् अथवा समाहारेऽपि अत्र पुंस्त्वं सौत्रम् अस्ति इति सूत्रेषु तथा भवति। लोके भवितुं नार्हति। वेदे अथवा वेदवत् सूत्राणि यानि भवन्ति तत्र तथा भवति। ष्टुनाष्टुः श्चुनाश्चुः इत्यत्र सर्वत्र सा एषा रीतिः भवति। तत्रापि समाहारे पुंस्त्वं स्वीक्रियते। एवं रीत्या अत्र समन्वयनं करणीयं भवतु। अन्ततः तर्हि बोधः कः अवगतः कः जातः इति चेत् ह्वा एतस्मात् वा एतस्मात् मा एतस्मात् च एवं पञ्चमी भवति। कर्मण्यण् इति समग्रमपि सूत्रम् अनुवर्तते अत्र। चग्रहणेन कर्मण्यण अण् इत्यतः आरभ्य यतोहि ततः अग्रिममेव सूत्रमस्ति। पश्यन्तु सम्यक्। प्रथमं सूत्रं भवति अस्मिन् पादे कर्मण्यण्, अग्रिमं भवति ह्वा वा मश्च इति। चग्रहणेन च इति अव्ययम् अस्ति सूत्रे। चग्रहणेन अणः अत्र स्वीकारः भवति। समीचीनं। धातोः प्रत्ययः परश्चेते अधिकारः आगतः इत्युक्तं सूत्रस्य अर्थः लिखितः अस्ति। पश्यन्तु एभ्यः अण् स्यात्। एभ्यः धातुभ्यः अण् इति प्रत्ययः भवति इति। सम्यक्। कर्मणि उपपदे सति तदपि न विस्मर्तव्यं। कर्म उपपदमपेक्षितम्। अतः ह्वा नाम ह्वेय इति धातुः भवति अत्र। ह्वेय स्पर्धायां शब्दे च। वा अर्थात् वेय इति धातुः भवति। तन्तुसन्तानार्थकः। वेय तन्तुसन्ताने। मा अर्थात् मां माने इति धातुः भवति। सम्यक्। तर्हि भवन्तः चिन्तयेयुः अस्य सूत्रस्य अपेक्षा का अस्ति। यतोहि कर्मण्युपपदे सति धातोः अण् प्रत्ययः एव खलु वक्तव्यः। सः तु कर्मण्यण् इत्यनेन सूत्रेण अपि खलु सिद्ध्यति। इति चेत् अग्रे उच्यते कापवादः नाम कप् प्रत्ययस्य बाधनाय एतत् सूत्रम् आरब्धमस्ति। तत् सूत्रं किं येन कप् प्रत्ययः प्राप्यते आतश्चोपसर्गे इति। तस्य बाधः भवतु। तेन कप् प्रत्ययः अत्र उच्यते तस्य बाधः भवतु। उपसर्गे उपपदे सति आकारान्तात् धातोः तत्र कप् प्रत्ययः विधीयते इति तस्य सूत्रस्य अर्थः अस्ति। तदर्थं प्रकृते इदम् उक्तं वर्तते। आतश्चोपसर्गे इति वा न न न भिन्नं सूत्रमस्ति। पश्यन्तु मया असङ्गतम् उक्तं। व्याख्यातरं पश्यामः। अत्र पश्यतु तदेव ननु कर्मण्यण् इत्येव सिद्धे किमर्थमिदम् इत्यतः आह कापवादिति आतोनुपसर्गे कः। एवम् एवम् एवं सम्यक्। आतश्चोपसर्गे इति न आतोनुपसर्गे कः
नाम उपसर्गः यदा उपपदभूतः न भवति, उपसर्गभिन्नः अनुपसर्गः कश्चन शब्दः अथवा किमपि प्रातिपदिकं पदम् इत्यादिकम् उपसर्गभूतं भवति, धातुः च आकारान्तः यदा भवति तर्हि तादृशात् धातोः कप्रत्ययः भवति इति उच्यते। इत्यस्य अणपवादस्य सः च कप्रत्ययः अणः अपवादः भवति। कर्मण्यण इत्यनेन विहितस्य अणः अपवादः भवति। कः? आतोनुपसर्गे कः। अतः तस्य अपवादस्यापि बाधनाय इदं सूत्रम् अस्ति। किं? वावामश्च। नाम अणः प्रतिप्रसवः अस्ति एषः। नाम कश्चन विधिः आरब्धः, तस्य केनचन बाधः क्रियमाणं भवति, तस्य बाधस्यापि बाधं विधाय पुनः तस्य विधेः क्वचित् प्रापणं प्रतिप्रसवः इत्युच्यते व्याकरणशास्त्रे। अतः एवं सूत्रार्थः भवति। उदाहरणं पश्यन्तु। स्वर्गह्वायः नाम स्वर्गं ह्वयते, एवमत्र विग्रहः करणीयः। कः धातुः अत्र? ह्वे। स्पर्धार्थकः भवति, शब्दार्थको वा भवति इत्युक्तं खलु। सम्यक्। एकक्षणम्। आतोनुपसर्गे कः अस्ति? हा तर्हि ह्वे एतस्य स्वर्ग अम् ह्वे इति अवस्थायां ह्वे इत्यत्र यः विद्यमानः एकारः तस्य आदेच उपदेशे शिति इत्यनेन सूत्रेण आकारान्तादेशः भवति। स्वर्ग अम् ह्वा, ततः ह्वावामश्च इत्यनेन आदौ तु कर्मण्यण् इत्यनेन अण् प्राप्तः भवति, परन्तु आतोनुपसर्गे कः इत्यनेन अणः बाधः क्रियते, पुनः कप्रत्ययस्य प्राप्तिः क्रियते। कप्रत्ययः अपि अत्र नापेक्षितः इति कृत्वा आतोनुपसर्गे कः इति सूत्रं प्रबाध्य प्रकृते वावामश्च इत्यनेन पुनः अण् प्रत्ययः एव अत्र प्राप्यते, विधीयते। अतः स्वर्ग ह्वा अ, अणः कः अवशिष्टः? अ। किमर्थम् अण् प्रत्ययः अपेक्षितः इति चेत् अण् अस्ति णित्। अणहणित्वात् प्रकृते आतो युक्तिन् कृतोः अनेन सूत्रेण ह्वा इत्यत्र विद्यमानस्य आकारस्य युक् इति आगमः भवति। स्वर्ग ह्वा य अ, स्वर्ग ह्वाय विभक्तिकार्यं कुर्मः। स्वर्ग ह्वायः, स्वर्ग ह्वायौ, स्वर्ग ह्वायाः इति रामशब्दवत् रूपाणि भवन्ति। नाम स्वर्गः मया जेतव्यः इति दृष्टिं स्थापयन् स्पर्धार्थम् आह्वयति यः, आगच्छतु युद्धं कुर्मः, एवं रीत्या स्पर्धां कर्तुम् आह्वयति यः कोऽपि, राक्षसो वा अन्यो वा, तादृशः कश्चन स्वर्गह्वायः भवति इति अर्थः ग्राह्यः। विशेषेण कस्मिन् अर्थे प्रयुक्तम् इति तु वाङ्मये प्रयोगाः अपि द्रष्टव्याः। सम्यक्। यतोहि ह्वे धातुः स्पर्धार्थकः वर्तते। एवं तन्तुवायः प्रसिद्धमस्ति उदाहरणं। सम्यक्। तर्हि तन्तुं वयति, तन्तु उपपदे सति वेय धातुः अस्ति तन्तुसन्तानार्थकः। अत्रापि तथैव आदेश उपदेशे शिति इत्यनेन आत्वं भवति तन्तु वा अण् युक् तन्तुवाय अतन्तुवायः। एवमेव धान्यमायः, धान्यं मायते, मायते वा मिमीते इति भवेत् वा, एकक्षणं दर्शयामि। माङ् माने इति धातुः अस्ति। किङ्गणीयः सः धातुः। माङ् माने, माङ् माने शब्दे च यः कोऽपि स्वीकर्तुं शक्यते, एषः अपि मिमीते इत्यपि स्वीकर्तुं शक्यते, जुहोत्यादिगणीयः। तर्हि अत्रापि धान्य मा अण् युक् धान्यमायः, नाम परिमापनं करोति यः धान्यस्य सः।
अतः इमानि उदाहरणानि भवन्ति। येषु उदाहरणेषु अथवा अस्मिन् सूत्रे कोऽपि प्रश्नः अस्ति चेत् वदन्तु मान्याः, अन्यथा वयं मङ्गलाचरणं कुर्मः। स्पष्टम्? स्पष्टं वा मान्याः? आम् आचार्य, आम्। अस्तु तर्हि अरुषा महोदय मङ्गलाचरणं कुर्मः। आमाचार्य। अस्तु अस्तु। ॐ विश्वानि देव सवितर्दुरितानि परासु वा, यद्भद्रं तन्न आसु वा। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। रौद्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहर्दिवन्तोऽष्टुयमानोऽप्यगुणो विभुर्विजयतेतराम्। पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकात्यायनपतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमः ऋषिभ्यो मनुभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः।